क्वचिद्भूमौ शय्या क्वचिदपि च पर्यङ्कशयनं क्वचिच्छाकाहारी क्वचिदपि च शाल्योदनरुचिः क्वचित् कन्थाधारी क्वचिदपि च दिव्याम्बरधरो मनस्वी कार्यार्थी गणयति न दुःखं न च सुखम्। नमः सर्वेभ्यः। आदौ पदच्छेदः। क्वचित् भूमौ शय्या क्वचित् अपि च पर्यङ्कशयनः क्वचित् शाकाहारी क्वचित् अपि च शाल्योदनरुचिः क्वचित् कन्थाधारी क्वचित् अपि च दिव्याम्बरधरः मनस्वी कार्यार्थी गणयति न दुःखं न च सुखम्। अत्र कविः मनस्विनः पुरुषस्य कथं कार्यलक्ष्यं भवति इति वर्णयति। कार्यसाधने एषः मनुष्यः, मनस्वी मनुष्यः किमपि न गणयति। पश्यामः किं किं न गणयति इति। कविः वदति क्वचित् भूमौ शय्या, भूमौ शय्यां रचयति। भूमौ एव शेते इत्यर्थः। अत्र पृथ्वीशय्यः इत्यपि पाठान्तरं वर्तते। शी धातुः क्यप् इति प्रत्ययः वर्तते तत्र। भूमिशायी इत्यपि पाठान्तरं वर्तते। किमपि वा भवतु, भूमौ शेते इत्येव अर्थः। भूमौ शय्यां विना, नाम हंसतूलादि तल्पेन विना तथैव शयनं करोति। क्वचित् इत्युक्ते केषुचित् सन्दर्भेषु। वस्तुतः क्व इत्युक्ते कुत्र इत्यर्थः, कुत्रचित्। कदाचित् इत्यपि अर्थं स्वीकर्तुं शक्नुमः। क्वचित् अपि च पर्यङ्कशयनः। शयनं मञ्चपर्यङ्कपर्यङ्काः खट्वयाः समाः। क्वचित् एषः मनुष्यः पर्यङ्के शयनं करोति। पर्यङ्के शयनं यस्य तथा पर्यङ्कशयनः। नाम हंसतूलादि तल्पयुक्ते पर्यङ्के मञ्चे सः शयनं करोति, सुखेन शयनं करोति। अत्र एकैकवारं भूमौ शयनं करोति, एकैकवारं पर्यङ्के शयनं करोति। इत्युक्ते सन्दर्भः कथमपि वा आयातु तथा तं स्वीकरोति इत्यर्थः। अग्रे वदति क्वचित् शाकाहारी। अस्त्री शाकं हरितकं शाकाख्यं पत्रपुष्पादि इति कोशकारः वदति। शाकः आहारः यस्य सः शाकाहारी। जग्धिस्तु भोजनं जेवनं लेह आहारः इति कोशकारः वदति। इत्युक्ते यथा निसर्गे मिलति तथैव खादति इत्यर्थः। संस्कारेण विना पाकम् अकृत्वा क्वचित् तत् रुचिकरं न भवेत्। तत्र लवणादि
वस्तूनि लवणादीनि वस्तूनि तत्र न स्थापिताः, अतः रुचिः न भवेत्, तदपि खादति इत्यर्थः। क्वचिदपि च शाल्योदनरुचिः, शाल्याः ओदनः शाल्योदनः, शाल्योदने रुचिः यस्य सः शाल्योदनरुचिः। रुचिः इत्युक्ते स्पृहायाञ्च गभस्तौ च रुचिः स्त्रियाम् इति कोशकारः वदति। नाम शाल्योदनं नाम मिष्टान्नं पाकं कृत्वा सज्जीकृतं पक्तं सम्यक् रीत्या सर्वं लवणादिकं सर्वं स्थापयित्वा सज्जीकृतं रुचिकरम् आहारं स्वीकरोति इत्यर्थः। तन्नाम यदि तद् मिलति तत् खादति, यदि न मिलति शाकाहारी भवति। क्वचित् कन्थाधारी, कन्था इत्युक्ते जीर्णं वस्त्रं, तेन कृतं तस्य युतकादि वस्त्राणि, तदेव धरति एकैकवारं, कन्थाम् एव धरति। कन्थां धरति इति कन्थाधारी, ताच्छील्येणिनिः। क्वचिद् अपि च दिव्याम्बरधरः, दिव्यम् अम्बरं दिव्याम्बरं, दिव्याम्बरं धरति इति दिव्याम्बरधरः। अम्बरं व्योम्नि वाससि इति कोशकारः वदति। वासांसि दिव्यानि वासांसि धरति इत्यर्थः। यदि दिव्याम्बरं न मिलति तर्हि कन्थां धरति, यदि मिलति दिव्याम्बरं धरति। एवं कथमपि भवतु तत् स्वीकरोति। कः मनस्वी, प्रशस्तं मनः अस्य अस्ति इति मनस्वी। तन्नाम सुखदुःखे समे कृत्वा लाभालाभे जयाजयौ, सुखदुःखे सुखं वा भवतु दुःखं वा भवतु, लाभः वा भवतु हानिः वा भवतु, जयं वा भवतु जयः वा भवतु अपजयः वा भवतु, तत्र समचित्तः यः भवति सः मनस्वी इति भवति। किमर्थं? सः कार्यार्थी, कार्यम् अर्थयते, तच्छीलः कार्यार्थी इति एकं निर्वचनं। नाम कार्यमेव यस्य लक्ष्यं भवति सः कार्यलक्ष्यं स्वीकृत्य कार्यसिद्ध्यर्थमेव कार्यं कुर्वन् फलप्राप्तिः एव तत्र तस्य लक्ष्यं स्थापयित्वा यः कर्म करोति सः मध्ये यद् दुःखम् आयाति यत् सुखम् आयाति तस्य गणनां न करोति इत्यर्थः। अत्र अर्थी इत्यत्र अर्थः अस्य अस्ति इति अर्थी, कार्येण अर्थी, यः कार्यं वहति अथवा कार्यं यस्य अस्ति सः कार्यरतः इत्यर्थः। तत्र महाभाष्ये कृद्वृत्तेस्तद्धितवृत्तिर्बलीयसी इति एकं वाक्यं वर्तते।
अतः अत्र कार्येण अर्थी इति निर्वचनमेव साधुतरम् इति विदुषाम् अभिप्रायः। सः कार्यार्थी न दुःखं न च सुखं गणयति। दुःखम् इत्युक्ते पीडा बाधा व्यथा दुःखम्, शर्मसात सुखानि च। जीवने कार्यसाधनपथि दुःखं वा भवतु सुखं वा भवतु समचित्तः भूत्वा स्वीकरोति, तद् अनुभवति इति कवेः आशयः अत्र। पुनरेकवारम् एतस्य अन्वयं पश्यामः। क्वचित् भूमौ शय्या, क्वचित् अपि च पर्यङ्कशयनः, क्वचित् शाकाहारी, क्वचित् अपि च शाल्योदनरुचिः, क्वचित् कन्थाधारी, क्वचित् अपि च दिव्याम्बरधरः, मनस्वी कार्यार्थी न दुःखं न च सुखं गणयति। एतत् पद्यं शिखरिणी वृत्ते वर्तते। भवन्तः विदुषा डॉक्टर कृ गणपतिभट्टमहाभागेन गीतं पद्यं श्रुतवन्तः। अनुसन्धानकारः महाबलभट्टः गोवा। धन्यवादः।